ग्राम देवताभ्यो नमः स्थान देवताभ्यो नमः वाणी हिरण्यगर्भाभ्यां नमः श्री लक्ष्मी नारायणाभ्यां नमः श्री उमा महेश्वरा सची पुरंदराभ्यां नमः माता पितृचरणकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः निर्विघ्नमस्तु सुमुखस्सैकदं कपिलो गजकर्णकलम्बोदर सविकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो बालचंद्रो गजानन द्वादशैतानि नामानि विद्यारंभे वाये च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नसज्जायते शुक्लांबरधरं देवं शशिवर्णं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिषितात् सिद्ध्यर्थं पूजितो येषुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये सर्वमंगलमांगल्ये नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नास्तेषां येषां हृदिस्थो भगवान् मंगलाय तनोहरि तदेव लग्नं दिनं तदेव ताराबलं चन्द्रबलं विद्याबलं दैवबलं तदेव लक्ष्मीपतेन्द्रेन्द्रस्वरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूतृध्रुवा नीतिर्मतिर्मम सर्वेष्वारंभकारेषु त्रयश्री देवादिशन्तु न सिद्धिं ब्रह्मेशा न जनार्दना विनायकं गुरुं भानुं ब्रह्म विष्णुमहेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकारसिद्धये अपसर्वन्तु ते भूता ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया अपक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषाम् अवरोधेन पूजा यदत्र संस्थितं भूतं स्थानमाश्रित्य सर्वतः स्थानं त्यक्त्वा तत्सर्वं यत्र तं भूतप्रेतपिशाचाद्यापक्रामन्तु राक्षसा स्थानादस्वदन्तर्न स्वीकरोमि भूतानि राक्षसा वापि यत्र तिष्ठन्ति केचन ते सर्वे गच्छन्तु पूजा कर्म एतैर्मन्त्रैः सर्वदिक्षु वामपादेन भूमिं त्रिवारम् उदकस्पर्श ततः वामभागे पूजारतलपूज तत्र वरुणावाहनं दत्त्वायामि ब्रह्मणा वन्दमान सदा शास्ते यजमानो अभिर्भियेडमानो समानायु प्रमुखी मकरस्थं पाशस्थं अम्बसाम् आवाहे प्रतिचिशं वरुणं भूर्भुवस्वस्मिन् कलशे वरुणं साङ्गं सपरिवारं सायुधम् आवायामि स्थापयं प्रतिष्ठापनं मनोज्योतिर्जुषतां माज्यस्य बृहस्पतिर्यज्ञमिमन्तनोत्तरिष्टं विश्वे देवा सहिमादयन्ताम् ॐ प्रतिष्ठा वरुणाय नमः वरुण सुप्रतिष्ठो प्रतिष्ठाप्य ॐ भूर्भुवस्व वरुणाय नमः सर्वोपचारार्थे गन्धाः पुष्पाणि समर्पयामि इत्यादि पंचोपचारे संपूज्य दत्त्वायामि अनेन पूजनेन वरुण प्रीयतां तथा नामिका कलशं प्रतिष्ठाय मन्त्रयेत् कलशस्य मुखे विष्णुकण्ठे रुद्र मूले तस्वरम्मा मध्ये मातृगणस्त्वा कुक्षौ तु सागरा सर्वे सामवेदवत् अंगैश्च सहिता सर्वे कलशां समाहिता गायत्री सावित्री शांतिभूषी आयान्तु मम शान्त्यर्थं दुरितक्षयकारका गंगे च वने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् ब्रह्माण्डोदरतीर्थानि करस्पृष्टानि तेरवे तेन सत्येन मे देवा तीर्थं देहि ततो पूजनं पूर्वे ऋग्वेदाय नमः दक्षिणे यजुर्वेदाय नमः पश्चिमे सामवेदानोत्तरे कलशमध्ये अपां पते संपूज्य गायत्र्या दिव्यो नमः कलशदेवता पंचोपचारेरभ्यर्च्य कलशं प्रार्थयेत् देवदानवसंवादे मध्यमाने उत्पन्नो सदा कुम्भो धृतो तत्त्वये सर्वतीर्थानि देवा सर्वे त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठा शिवः स्वयं तमेवासि विष्णुतं च प्रजापति आदित्या वसो रुद्रा विश्वे देवा त्वयि तिष्ठन्ति सर्वेऽपि यतः काम तत्प्रसादादिवां पूजां कर्तुमे जलोद्भव सान्निध्यं कुरु मे देव प्रसन्नो अंकुशमुद्रया सूर्यमण्डला सर्वाणि तीर्थानि आवाह्य भौमिति कवचेन मत्स्यमुद्रयाच्छाद्य भौमिति मूलेन अष्टवारं वैमन्त्र तस्मादुदकादुदकं गृहीत्वा पूजात् तां च पुनः स्वल्पोदकमादाय स्वात्मानं अपवित्रो वा सर्वावस्थां यस्मरेत् पुण्डरीकाक्षं सभाय आपो इष्टामयो भुवस्थान ऊर्जे दधात न महेरणाय चक्षसे योभस् तस्य भाजयते हनौषधिरिव मातरा तस्मात् यस्य क्षाय जनता आपो जनेथा च न पश्चात् कलशकमुद्राम् अथ दीपपूजनम् अग्निर्ज्योतिर्ज्योतिरग्नि स्वाहा सूर्यो ज्योतिज्योतिः सूर्य स्वाहा ज्योतिर्वर्चा स्वाहा ज्योतिः सूर्य सूर्यो ज्योति स्वाहा भूर्भुवः स्वः दीपस्य देवताय नमः आवाहयामि सर्वोपचारार्थे
समर्पयामि नमस्करोमि तं अग्निऋषिः पवमान पाञ्चजन्य पुरोहिता तमीमहे महागयम् उपयाम गृहीतोऽग्नित्वा एकतयो निरग्नित्वा भूर्भुवस्व शङ्खदेवताय नमः आवायामि सर्वोपचारार्थे गन्धापुष्पाणि नमस्करोमि नमिता सर्वदेवैश्च पाञ्चजन्यमनुष्ये पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खमुद्रां घण्टापूजनमागमार्थदेवानां कमला घण्टानादं प्रगुर्वीत अवस्ताद् घण्टां सुपर्णो शिखर्त्वा शिविते शिरो गायत्रं चक्षुर्तोम आत्मा सिन्दाग्निशृङ्गान् यजुः सामते तनुर्वामदेव्यं यज्ञाज्ञं पुत्रं दृष्ट्या सपाः सुपर्णो शिखर्त्वा दिवं भूर्भुवस्व घण्टस्थाय गरुडाय नमः आवायामि सर्वोपचारार्थे गन्धापुष्पाणि नमस्करोमि गरुडमुद्रां प्रदर्शयेत् ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्री ब्रह्मणोऽन्नी द्वितीये परार्धे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशां इंद्रप्रस्थप्रदेशे श्री विश्वनाथ संन्यास आश्रमे शिंगलनाम संवत्सरे श्री सूर्य दक्षिणायने मासा प्रथमानुकृष्टमे मासे कार्तिक मासे कृष्णपक्षे अद्यवर्तन्यायां सुपुण्यतिथौ अमावास्यायां सुपुण्यतिथौ रविवासरे स्वाति नक्षत्रे आयुष्मान योगे शकुनिकर्णे तुला राशि श्री सूर्य राशि स्थिते श्री सूर्ये मेष राशि स्थिते देवगुरौ शेषेषु ग्रहेषु यथा यथा राशिस्थानस्थितेषु सत्सु एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ न गोत्र शुभ स्मृति पुराणोक्त पुण्य फल प्राप्त्यर्थम एक वाचिक मानसिक सांसर्गिक चतुर्विध पातक दुर्वित क्षयार्धम धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्ध्यर्थम च श्री परमेश्वर प्रत्यर्थम च अद्य महालक्ष्मी पूजन निमित्त दीपावल्यां गणेशाम्बिकयोः पूजन पूर्वकं महालक्ष्म्या पूजनम् अभिषेकं च अहं करिष्ये यजाग्रतो दूरमुदैति दैवं तदुसुतस्य तथैवैति दूरङ्गम ज्योतिरेकं तन्मे मनः शिवशङ्करमस्तु सिद्धिरस्तु ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमातमजा लंबोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रम् उद्यद्दिवाकरनिभोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं या श्री स्वयं सुकृतिनां भवनेश्वरलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजनप्रभवत्सल तां तां नतासु परिपालयति अम्बे अम्बिके अम्बालिके न मानयति कश्चन स्वशस्त्रशिखा सुभद्रिकां काम्पी दुर्गे स्मृता हर्षि भीतिमशेषजन्तो स्वस्ते स्मृता मतिमती वसुवां ददासि दारिद्र्यदुःखभयार्णिका उपकारकरणा सदा मनसा काममाकूतिं वाचा सत्यमसीमयि पशूनां रूपन्यशेषो श्रीसहितां मयि गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः ध्यायामि आवाहनं सहस्रशीरेखा पुरुषः सहस्राक्ष सहस्रपात स भूमिगुं शरदशवित्वाततिशसां आगच्छ देवदेवेश तेजोराशि जगत्पते क्रियमाणा मया पूजां गृहाण गणेशाम्बिकाभ्यां नमः
महालक्ष्म्यै नमः आवाहनं समर्पयामि आसनं पुरुषये वेदगुं सर्वं यद्भूतं यदन्येनातिरोहति रम्यं सुशोभनं दिव्यं सर्वसौख्यकरम् आसनं च मया दत्तं गृहाण परमेश्वर गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः आसनं समर्पयामि पाद्यं एतावान् महिमातो ज्यायांश्च पादोश्च विश्वाभूतानि त्रिपादशाम् उष्टोदकं निर्मलं च सर्वसौगन्धसंयुतं पादप्रक्षालनार्थाय दत्तं ते गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः पादयोपाद्यं समर्पयामि अर्घ्यं त्रिपादोर्धौतेत्पुर पादोस्येहा भवत् पुनः ततो विखं व्यक्राम शासनानसने अर्घ्यं गृहाण देवेश गन्धपुष्पा ताम्रपात्र फलतो यशवनितं गणेशाम्बिकाभ्यां नमः हस्तयो आचमनीयम् ओम ततो विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्य तपसा भूमिमतो सर्वतीर्थ समायुक्तं सुगंधिं निर्मलं जलम् आचम्यतां मया दत्तं गृहीत्वा गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः समर्पयामि स्नानं तस्माद्यज्ञा सर्वभूता संभृतं पृषदाज्यं पशुस्तां चक्रे वायव्यं ग्राम्या सजे गंगा सरस्वती रेवा पयष्टि नर्मदा जले स्नापितोऽसि मया देव शान्तिं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः स्नानं समर्पयामि पयस्नानम् ओं पयः पृथिव्या पयो कदि दिव्यन्तरिक्षे पयोधाः पयसतिः प्रदिशः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै जीवनं परं पावकं यज्ञ हेतुश्च पयस्नानार्थं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः पयस्नानं पयस्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्विनः श्वेतः ऋणस्ते रुद्राय पशुपतये करणाय बलिप्ता रौद्रा नभोरूपाः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं सव दधिस्नानम् ओं दधिक्राम्णो अकारिशं ज्येष्ठो रसस्य वाजिनः सुरभिनो प्रण आयुगुंसिता मधुरां रसि दध्यानीतं मया ध्यानार्थं गणेशाम्बिकाभ्यां नमः दधिस्नानं सव दधिस्नानान्ते शुद्धोदकस्नानं ओं शुद्धबालः सर्वशुद्धबालो मणिबालशास्त्रिनः ऋणस्ते रुद्राय पशुपतये करणाय बलिप्ता रौद्रा नभो पार्जन गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं सव घृतस्नानम् ओं घृतं मिमिक्षे घृतं अस्य योनि घृते श्रितो घृतं अनुषधमावमादयस स्वाहा कृतं वृषभ गणेशाम्बिका घृतं तुभ्यं प्रदर्शयामि स्नानार्थं गणेशाम्बिकाभ्यां नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्विनः श्वेतः ऋणस्ते रुद्राय पशुपतये करणाय अवलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ओम मधुवातारिताय ते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्तोषधि मधुनक्तमुतो मधुमत्पार्थविकुङ्ग्रज मधुदेवरस्तु नः पिता मधुमान् मधुमा अस्तु सूर्यः माध्वीर्गावो भव गणेशाम्बिका पुष्टिकरं दिव्यं स्नानार्थं गणेशाम्बिकाभ्यां नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्विनः श्वेतः ऋणस्ते रुद्राय पशुपतये करणाय अवलिप्ता रौद्रा नभो रूपाः पार् गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ओम अपाग्मुरसमुद्धय सगुं सूर्ये सन्तगुं समाहितम् अपाग्मुरसस्यो घृतोऽसीन्द्राय त्वां जुष्टं गृह्णामि स्नानार्थं गणेशाम्बिकाभ्यां नमः
स्नानं समर्पयामि शर्करा स्नानान्ते शुद्धो ओम शुद्ध बालः सर्वशुद्ध बालो मणिबालस्ताश्विनः श्वेतः ऋणस्ते रुद्राय पशुपते कर्णायामावलिप्ता रौद्रा नवो रूपाः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदक स्नानं शुद्धोदक स्नानान्ते आचमनीयं जलं सो तथा पंचामृत स्नानम् ओम पंचनद्यः सरस्वतीमपि यन्ति शस्त्रोत् सरस्वती तु पंचधासो देशे भवत् गणेश दधिकृतं मधु स्नानार्थं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः पंचामृत स्नानं पंचामृत स्नानान्ते शुद्धो ओम शुद्ध बालः सर्वशुद्ध बालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुद्राय पशुपतये कर्णायामावलिप्ता रौद्रा नभो गणेशाम्बिकाभ्यां नमः शुद्धै नमः शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि गन्धर्वाखनस्त्वामिन्द्रस्त्वां बृहस्पतिस्त्वामोखदे सोमो राजा विद्वान् दस्मादौ गणेशाम्बिकाभ्यां नमः गन्धोदक स्नानं गन्धोदक स्नानान्ते शुद्धो ओम शुद्ध बालः सर्वशुद्ध बालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुद्राय पशुपतये कर्णायामावलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदक स्नानं शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि ओम त्र्यंबकं जजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे नमः सुगन्धितैलस्नानं समर्पयामि सुगन्धितैलस्नानान्ते शुद्धो ओम शुद्ध बालः सर्वशुद्ध बालो मणिबालस्ताश्विनः श्वेतः ऋणस्ते रुद्राय पशुपतये कर्णायामावलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धै नमः शुद्धोदक स्नानं शुद्धोदक स्नानान्ते आचमनीयं जलं उद्वर्तन स्नानं ओम अगुंसुनाते अगुंसुः पृच्छतां परुखा परो गन्धस्ते सोम मदाय रस उद्वर्तन स्नानं समर्पयामि गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः उद्वर्तन स्नानान्ते शुद्धो ओम शुद्ध बालः सर्वशुद्ध बालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुद्राय पशुपतये कर्णायामावलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धै नमः शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि तथा गन्धं गन्धद्वारां दुराधर्षां नित्यपुष्टां ईश्वरीं सर्वभूतानां तां श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं नमित यदप्रिया दूषतः सभः नविष्टयामति योजानिन्द्रते हरि अक्षतांश सुरश्रेष्ठ कुंकुमाक्ता मया निवेदिता भक्त्या गृहाण गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः अक्षतान् समर्पयामि अक्षतान्ते पुष्पाणि ओम लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनो व्याप्तम् इष्टन्निखान नमो बिल्मिने च कवचिने च नमो बर्मिणे च वरुथिने च नमः श्रुताय तु सेनाय च नमो दुन्दुभ्याय च काण्डात् काण्डात् प्ररोहन्ति परुखा परुषस्परिये वानो दुर्वे प्रतनुशास्त्रे श्रीमन्महागणाधिपतये नमः दुर्वाङ्कुरान् समर्पयामि ओमिदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्पाग् महालक्ष्म्यै नमः उत्तरे निर्माल्यं विसृज्य पुनः गन्धात् पुष्पैः सम्पूज्य अथाभिषेकम् ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव ब्रह्मासि त्वं साक्षादात्मासि नित्यमृतं वच्मि सत्यं वच्मि अवतं माम् अवभक्तारम् अवश्रोतारम्
अवानुचानम अवशिष्यम अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि तम वाङ्मयस्तं चिन्मयस्तं आनन्दमयतं ब्रह्ममयतं सच्चिदानन्दात् प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति त्वं भूमिरापो अनलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीता तं अवस्थात्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधार तं शक्तित्रयात्मक त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुं तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरं अकारो मध्यमरूपम् अनुस्वारस्याम् इन्दुरुत्तररूपं नादासन्धानं संहिता सैषा गणेश विद्या गणकर्षि निश्चित गायत्री छंदा गणपतिर्देवता उंगं गणपतये नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्टादो प्रकृते एवं ध्यायति यो नित्यं स योगी योगिनां वर नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाथ शिवसुताय श्रीभारतमूर्ते ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खलु इदं त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तास्तं वाङ्मयस्तं चिन्मयस्तं आनन्दमय तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं त्वयि लयमेष्यति सर्वं त्वयि प्रत्येति तं भूमिरापो अनलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीता तं अवस्थात्रयातीता तं देहत्रयातीता तं कालत्रय तं मूलाधारस्थो तं शक्तित्रयात्मक त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुं तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरार्धेन रचितं तारेण रुद्धम् एतत्त्वमनुसरं गकार पूर्वरूपम् अकारो अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिशैषा गणेश विद्या गणकर्षि ओम गंगणपते नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पिनं देवं जगत्कारणमच्युतमाविर्भूतं सृष्टादो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वर नमो व्रातपते नमो गणपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने सुश्रुताय श्रीवत् ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खलु इदं ब्रह्म साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तास्तं वाङ्मयस्तं चिन्मय तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं त्वयि लयमेष्यति सर्वं त्वयि प्रत्येति त्वं भूमिरापो अनलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीता तं अवस्थात्रयातीता तं देहत्रयातीता तं कालत्रयातीता
त्वं शक्तित्रयात्मक त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुं तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरार्धेन्द्रजितं तारेण रुद्धं एतत्त्वमनुस्वरूपकार अकारो मध्यम रूपम अनुस्वार शांत रूपम बिंदु उत्तर रूपम नाद संधानम संगीता संदेशा गणेश विद्या गणपतिर्देवता ओं गणपते नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं वरदं च वरदं हस्तिर्बिभ्राणं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्टादो प्रकृते एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो गणपते नमो प्रमदपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये ओम सर्वे वै देवादेवतस्तु काशित्तं महादेवीति सा वृद्धं ब्रह्मस्वरूपिणी मत्ता प्रकृतिपुरुषात्मकं जगत्शून्यं च अहमानन्दानानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्येऽहं पञ्चभूतानि अहम् अखिलं जगद्वेदोऽहम् अवेदोऽहं विद्याहम् अविद्याहम् अजाहम् अहम आदित्य ऋतविश्वदेवैः अहमित्रा वरुणा बुभौ विभर्मि अहमिन्द्राग्नि अहमस्विना बुभौ अहं सोमं दष्टारं भूषणं भगुं अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं सुप्राभ्ये यजमानाय शृण्वते अहं राष्ट्रिसङ्गमनि वसूनां चिकीर्षि प्रथमाय यज्ञानाम् अहं शुभे पितरमस्य मूर्धन् य एवं वेद स दैवीं समुपदवाप्नोति ते देवा ब्रुवन् नमो देव्यै महादेव्यै शिवाय सत्तं नमः नमः प्रकृते भद्राय नियता तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्फलजुष्टां दुर्गां देवीं शरणं प्रपद्यामि असुरान्नाश्रित्रे ते नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपा सा नो मन्द्रे समूर्जं दुहाना धेनुर्भागस्मानपसुस्तयतो कालरात्रिं ब्रह्मस्तुतां वैष्णवीं सरस्वतीमदित्यं दक्षद्वितरं नमाम पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी अदितिर्यजनिष्ठदक्षया दुहिता तव तां देवान्नुजायन्त भद्रामृतबन्धव कामो योनि कमला वज्रपाणिगुहा सा पुनर्गुहा सकला माया च पुरुच्चैषा विश्वमातादिविद्यो महेशा शक्ति सा विश्वमोहिनी पाशां तरुणबान्धरा एषा श्रीमहाविद्या अस्तु भगवती मातरस्वान् पायि सर्वता सैषाष्टो वसवा सैषैकादश रुद्राः सैषा सैषा विश्वे देवाः सोपासोपाश्च सैषा या दधानासुरा रक्षांच विशाचा यक्षा सिद्धाः सैषा ब्रह्म विष्णुरूपिणी सैषा प्रजापतीन्द्रमनवा सैषा ग्रह नक्षत्र ज्योतिषी कला काष्ठादिकालरूपिणीं तामहं प्रणोमि नित्यं पापापहारिणीं देवीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियतिकार संयुक्तं वीतिहोत्रसमन्वितमार्धेन्द्रहितं देव्या बीजं सर्वात् एवमेकाक्षरं ब्रह्म यतया शुद्धचेतसा ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशय वाङ्माया षष्ठं भक्तिसमन्वितं सूर्यो वां श्रोत्रबिन्दु संयुक्तार्ततीयक नारायणेन सम्मिश्रो वायुश्च विच्चैनवारणको न स्यात् महदानन्ददायक हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्गधरां सौम्यां वरदा त्रिनेत्रां रक्तवसनां भक्तकां दुगां भजे नमामि त्वां महादेवी महाभयविनाशिनीं महादुर्गा प्रशमनीं महाकारुण्य यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मान्ते अज्ञेया यस्यान्तो न लभ्यते तस्मान्ते यस्या लक्ष्यं नोपलक्ष्यते तस्मान्ते अलक्ष्या यस्या जननं नोपलभ्यते तस्मान्ते एकैव सर्वत्र वर्तते तस्मान्ते एका एकैव विश्वरूपिणी तस्मान्ते नैका तैव उच्यते अज्ञेयानन्ता मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा तां दुर्गां दुर्गमां देवीं दुराचार विघातिं नमामि भवभीतों संसारात् इदम् अथर्वशीर्षं यो अधीते स पञ्चतर्वशीर्ष इदम् अथर्वशीर्षम् अज्ञात्वा योर्चां स्थापयति शतलक्ष्मीं वरयित्वा पिशो अर्चा सिद्धिं
शतमष्टोत्तरं चास्य पुरस्सर्या विधिस्मृता दशवारं पठित्यस्तु सद्य पापै महादुर्गाणि तरति महादेव्या प्रसादतः सायमधियानोदिशतं पापं न प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो निशीथे तुर्यसन्ध्यां जप्त्वा वाक्शुतिर्भवति नूतनायां प्रतिमां जप्त्वा देवता प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमा संज्ञां महादेवी सन्निधौ जप्त्वा महामृतं दर्शयामि सर्वे वै देवादिवतस्थो काशित्वं महादेवीति सावृतं ब्रह्मस्वरूपिणी शून्यं चाहमानन्दानानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्येऽहं पञ्चभूतानि अहमखिलं वेदोऽहम् अवेदोऽहं विद्याहम् अविद्याहम् अजाहम् अनजाहम् अधश्चोर्ध्वं तिर्यक्चाहम् अहं रुद्रे वीरवस्मि अहम् आदित्यैरुत्तमस्य देवैः अहं मित्रा वरुणा बुभो विभर्मि अहम् इन्द्राग्नि अहम् अश्विना बुभो अहं सोमं दष्टारं पूषणम् अहं विष्णुमुरुक्रमं ब्रह्माणम् उत प्रजापतिं दधामि अहं दधामि द्रविणं वहिष्पते सुप्राभि यजमानाय अहं राष्ट्री संगमनी वसूनां चिकीर्षि प्रथमा यज्ञानाम् अहं सुवे पितरमस्मि मम यो नीरवसन्तः समुद्रे य एवं वेद सदैव सौदवाप्नोति ते देवा नमो देव्यै महादेव्यै शिवाय सत्तं नमः नमः प्रकृते भद्राय नियता तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सृष्टां दुर्गां देवीं शरणं प्रपद्यामि सुरान्नाश्रयेत् देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्दिरे समूर्जं दुहाना कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीं अदितिं दक्षद्वितरं नमामि पावनां महालक्ष्मीं च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी अदितिर्यजनिष्ठदक्षया दुहिता तव तां देवानुजायन्त भद्रां कामो योनि कमला वज्रपाणिर्गुहा सा मातु पुनर्गुहा सकला माया च पुरुषै सा विश्वपातादिविद्योमये सा तु शक्ति सा विष्णु पाशाङ्कुतनुबान्धरा सा श्रीमहाविद्या य एवं वेद सशोकं तरति नमस्ते अस्तु मातरस्मान् पाहि सर्वथा सैषाष्टो वसवा सैषैकादश रुद्राः सोमपाश्च सैषा यातु धानासुरा रक्षांस पिशाचा यक्षा सिद्धाः सैषा ब्रह्मस्वरूपिणी सैषा प्रजापतीन्द्रमनवा सैषा ग्रह नक्षत्र ज्योतिषी कलाकाष्ठादि तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां बीयधिकार संयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्द्रहितं देव्या बीजं सर्वात् एवमेकाक्षरं ब्रह्म यतया शुद्धचेतसा ध्यायेति परमानन्दमया ज्ञानां पुराश्रय वाङ्माया षष्ठं भक्तसमन्वितं सूर्यो वां श्रोत्रबिन्दु संयुक्तार्तीयक नारायणेन सम्मिश्रो भाविष्या विच्चैनवारणको न स्यात् महदानन्ददायक हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुधरां सौम्यां वरदा त्रिनेत्रां रक्तवसनां भक्तकामदुघां भजे नमामि त्वं महादेवी महाभयविनाशिनी महादुर्गा यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मान्ते अज्ञेया यस्यान्तो न लभ्यते तस्मान्ते अनन्ता तस्मान्ते अलक्षा यस्या जननं नोपलभ्यते तस्मान्ते अजा एकैव सर्वत्र वर्तते तस्मान्ते एकैव विश्वरूपिणी तस्मान्ते नैकातये उच्यते अज्ञेया अनन्ता अलक्षा जानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा तां दुर्गां दुर्गमां देवीं दुराचारविघातिर्नमामि भवभीतोऽहं संसारात् इदम् अथर्वशीर्षं यो अधीते स पञ्चथर्वशीर्ष इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति शतलक्ष्मदत्वापीश्वर्चा शतमष्टोत्तरं चास्य पुरस्सर्या दशवारं पठित्यस्तु सद्य पापै प्रमुते महादुर्गाणि तरति महादेव्या सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं सायं प्रातः प्रयुञ्जानो पापो भवति निशीथे तुर्यसन्ध्यां जप्त्वा वाक्षुतिर्नूतनायां प्रतिमां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां भौमा शून्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति एवं ओम सर्वे वै देवादिवतस्थो काशित्वं महादेवीति सा वृद्धं ब्रह्मस्वरूपिणी मत्ता प्रकृतिपुरुषात्मकं जगत्
अहमानन्दानानन्दो अहविज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतानि पञ्चभूतानि अहमखिलं जगद्वेदोऽहं अधस्तोर्धं च तिर्यक्चाहम् अहं रुद्रे बिर्वसु अहम् आदित्ये ऋतवसे देवैः अहमित्रा वरुणा भुवो विवर्मि अहमिन्द्राग्नि अहं सोमं दष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणं उत प्रजापतिम् अहं दधामि द्रविणो स्मृते सुप्राप्यजमानाय शृण्वते अहं राष्ट्रे चिकित्से प्रथमायज्ञानाम् अहं शुभे पितरमस्य मूर्धन् मम योनिरवसन्ता य एवं वेद स दैवीं सोदवाप्नोति ते देवा ब्रुवन् नमो देव्यै महादेव्यै शिवाय नमः प्रकृत्यै भद्राय नियता तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले दुष्टां दुर्गां देवीं शरणं सुरान्नाशयित्रै ते नमः देवीं वासमजनेन्द्रदेवास्तां विश्वरूपां सा नो मन्द्रे समूर्जं दुहाना धेनुर्भागस्मान् कालरात्रिं ब्रह्मसुतां वैष्णवीं द्वितरं नमाम पावनां शिवां महालक्ष्मी विद्ये सर्वशक्ति तन्नो देवीं अदितिर्यजनिष्ठदक्षया दुहिता तव तां देवानुजायन्त भद्रां कामो योनि कमला वज्रपाणिर्गुहा सा पुनर्गुहा सकला माया च पुरुषैषा एषा विश्वमोहिनी पाशाङ्गधनुबान्धरा एषा श्रीमा य एवं वेद स शोकं नमस्ते अस्तु भगवती मातरस्मान् पायि सर्वथा शैषाष्टौ वसवा शैषैकादशरुद्राः शैषा सोमपासोपाश्च शैषा यातु धानासुरा रक्षान्ति पिशाचा यक्षा सिद्धाः शैषा सुतरस्तम शैषा ब्रह्म विष्णुरूपिणी शैषा प्रजापतीन्द्रमनवा शैषा ग्रह नक्षत्र ज्योतिषे कलाकारस्तादि तामं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां बीयदीकारसंयुक्तं बीतिहोत्रसमन्वितम् अर्धेन्द्रहितं देव्या बीजं सर्वार्थसाधकमेवमेकाक्षरं ब्रह्म यतया ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशय वाङ्माया षष्ठं भक्तसमन्वितं सूर्यो वां श्रोत्रबिन्दु संयुक्ता नारायणेन सम्मिश्रो वायुश्च विच्चैन वारणपुनः स्यात् महदानन्ददायक हृत्पुण्डरीकमध्यस्थां प्रातः सूर्य पाशाङ्गधरां सौम्यां वरदाभयस्तकां त्रिनेत्रां रक्तवसनां भक्तकां नमामि त्वं महादेवी महाभयविनाशिनीं महादुर्गा प्रसवनीं महाकारुण्य यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मात् यज्ञेयास्यान्तो न लभ्यते तस्मात् यस्या लक्ष्यं नोपलक्ष्यते तस्मात् अलक्ष्या यस्या जनं नोपलभ्यते तस्मात् एकैव सर्वत्र वर्तते तस्मात् एका एकैव विश्वरूपिणी तस्मात् तेनैका तैव उच्यते यज्ञेया अनन्ता लक्षाजान् मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा तां दुर्गां दुर्गमां देवीं दुराचार विघातिर्नमामि बहुभीतोऽहं संसारान् इदम् अथर्वशीर्षं यो अधीतेषा पञ्चथर्वशीर्षम् इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति शतलक्षवर्षत्वापीशो अर्चा सिद्धिं शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृता दशवारं पठित्यस्तु सद्य पापै महादुर्गाणि तरति महादेव्या प्रसादतः सायमधियानोदिविशकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति निशीथे तुर्यसन्ध्यां जप्त्वा भास्करि नूतनायां प्रतिमां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां भौमाशून्यां महादेवी सन्निधौ जप्त्वा महामृतं तरति स महामृतं तरति य एवं ॐ दिग्गस्तिभिः कनककुम्भमुखावशिष्टः सर्वाहिनी विमलचारुजलावृतां किं प्रातर्नमामि जगतां जननीमशेषलोकाधिनाथगृहिणीम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरतस्रजां चन्द्रां हिरण्यं लक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीं यस्यां हिरण्यं बिन्देयं कामस्वम् अस्य पूर्वामृतमध्यम् अस्तिनाथप्रबोधिनीं श्रियं देवीं पवये श्रीर्मां कां स्वस्मितां हिरण्यप्राकारां आर्द्रं जलन्धिं तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां तामिव
चंद्रां प्रवासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टा तां पत्नीं शरणम् अलक्ष्मीर्मेण शतां तां वृणेयादित्यवर्णे तव शोधिजातो वनस्पतिस्तव वृक्षो तस्य फलानि तपसा नुदन्तु मायान्तराय देवशखकीर्तिश्च मणिना सह प्रादुर्भूतोऽसु राष्ट्रेऽस्मिन् कृत्यं मृत्यु ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् गन्धद्वारां दुराधरसां नित्यपुष्टां ईश्वरीं सर्वभूतानां तामेव मनसा काममाकूतिं वाच सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्री कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासय मे आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां ऋणुलक्ष्मीं जातवेदो आर्द्रां यकर्णिमष्टिं सुवर्णां सूर्यां ऋणुलक्ष्मीं जातवेदो मा ताम् आवह जातवेदो लक्ष्मीमनपगाविनीं यस्यां हिरण्यं विद्ये सुक्तं पंचदशं च श्रीकाम शतकं जपे श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नसृजां चन्द्रां हिरण्यलक्ष्मीं जातवेदो ताम् आवह जातवेदो लक्ष्मीमनपगाविनीं यस्यां हिरण्यं अस्य पूर्वां रथमध्याम् अस्तिनाथ प्रबोधिनीं श्रियं देवीं पवये श्रीर्मा कांसोस्मितां हिरण्यप्राकारां आर्द्रं जलद्यं तृप्तां पद्वेशितां पद्मवर्णां तां यो चन्द्रां प्रवासं यशसा ज्वलन्तीं श्रियं लोके देवजुष्टा तां पद्मिनीं शरणम् अलक्ष्मीर्मेण शतां तां वृणेयादित्यवर्णे तव शोधिजातो वनस्पतिस्तव वृक्षोत बिल्वा तस्य फलानि मायान्तरायाश्च बाह्या उपैतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो कृत्यं मृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीम् अभूतिमसमृद्धिं च सर्वान् गन्धद्वारां दुराधरसां नित्यपुष्टां ईश्वरीं सर्वभूतानां तामेव मनसा काममाकूतिं वाच सत्यमसीमयि वसूनां रूपमन्यस्य मयि श्री कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवी मातरं श्रियं वास आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यलक्ष्मीं जातवेदो आर्द्रां यकर्णिमष्टिं सुवर्णां सूर्यां हिरण्यलक्ष्मीं जातवेदो मावह ताम् आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं विन्देयं पुरुषानं या शुचिव्रतो भूत्वा जुह्यात् सुक्तं पंचदशं च श्रीकाम शततं जपे श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नसृजां चन्द्रां हिरण्यलक्ष्मीं जातवेदो ताम् आवह जातवेदो लक्ष्मीमनपगाविनीं यस्यां हिरण्यं विन्देयं कामस्वम् श्रीर्मां देवतां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रं जलद्यं तृप्तां तर्पयन्तीं पद्वेशितां पद्मवर्णां तां यो चन्द्रां प्रवासां यशसा श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेण शतां तां वृणेयादित्यवर्णे तव शोधिजातो वनस्पतिस्तव वृक्षो तस्य फलानि तपसा नुदन्तु मायान्तराय उपैतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो कृत्यं मृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् गन्धद्वारां दुराधरसां नित्यपुष्टां ईश्वरीं सर्वभूतानां तामेव वाच सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्री कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरम् आपसृजन्तु स्निग्धानि चिक्लीत निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां सूर्यां हिरण्यलक्ष्मीं जातवेदो मावह ताम् आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं विन्दितं रावोदास्यस्वां या शुचिव्रतो भूत्वा जुह्यात् सुक्तं पंचदशं च श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नसृजां चन्द्रां हिरण्यलक्ष्मीं जातवेदो ताम् आवह जातवेदो लक्ष्मीं
यस्यां हिरण्यं विन्देयं कामस्वम् अश्वपूर्वामृतमध्यम् अस्तिनाथ श्रियं देवीपवये श्रीर्मां कांसोऽस्मितां हिरण्यप्राकारम् आरद्रं जलद्यं तृप्तां दर्पयन्तीं पद्मेशितां पद्मवर्णां तां यो चन्द्रां प्रभासं यशसा तां पद्मिनीं शरणं आदित्यवर्णे तपसो जिजातो वनस्पतिस्तव वृक्षोत बिल्वादस्य फलानि तपसा नुदन्तु मायान्तराय उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतो कृत्यं वृद्धि ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं ईश्वरीं सर्वभूतानां तां यो काममाकुतिं वाचा सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्री कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरम् आपाश्रयन्तु स्निग्धानि चिक्लित नित्यदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां चन्द्रां मृडुलक्ष्मीं जातवेदो मा यस्यां हिरण्यं विन्दे या शुचि प्रयतो भूत्वा जुहुयात् सुक्तं पंचदशतं च श्रीकाम ओं हिरण्यवर्णां हरिणीं सुवर्णसजां चन्द्रां हिरण्यलक्ष्मीं जातवेदो मावह तां आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं विन्देयं कामस्वम् अश्वपूर्वामृतमध्याम् अस्तिनाद श्रियं देवीपवये श्रीर्मां कांसोऽस्मितां हिरण्यप्राकारम् आर्द्रं जलद्यं तृप्तां तर्पयन्तीं पद्मेशितां तां यो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टा तां पद्मिनीं शरणं आदित्यवर्णे तपसो धिजातो वनस्पतिस्तव वृक्षो तस्य फलानि तपसा नुदन्तु मायान्तराय उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतो कृत्यं मृत्यु ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नास् अभूतिमस्मृद्धिं च सर्वाणि गन्धद्वारां दुराधर्षां नित्यपुष्टां ईश्वरीं सर्वभूतानां तां यो मनसा काममाकुतिं वाचा सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्री कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वास मातरं पद्ममालिनीम् आपाश्रयन्तु स्निग्धानि चिक्लित नित्यदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां आर्द्रां व्याकरणीमष्टिं सुवर्णां यस्यां हिरण्यं या शुचि प्रयतो भूत्वा जुहुयात् सुप्तं पंचदशतं च श्रीकाम ओं हिरण्यवर्णां हरिणीं सुवर्णसजां चन्द्रां हिरण्यलक्ष्मीं जातवेदो तां आवह जातवेदो लक्ष्मीमनभगाविनिव्यस्यां हिरण्यं अश्वपूर्वामृतमध्याम् अस्तिनाथ प्रबोधिनीं श्रियं देवीं पवये श्रीर्मा कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रं जलद्यं तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां तां यो चन्द्रां प्रभासं यशसा श्रियं लोके देवजुष्टामुदारं ताम् आदित्यवर्णे तपसो धिजातो वनस्पतिस्तव वृक्षोत बिल्वादस्य फलानि मायान्तरायाश्च बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च प्रादुर्भूतोऽसुरास्तेऽस्मिन् कृत्यं मृत्युददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीम् अभूतिमस्मृतिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीम् ईश्वरीं सर्वभूतानां तां यो मनसा काममाकुतिं वाचा सत्यमसीमयि पशूनां मयि श्री सरतां यशा कर्दमेन श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपाश्रयन्तु स्निग्धानि चिक्लित नित्यदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां चन्द्रां हिरण्यलक्ष्मीं जातवेदो मावह सुवर्णां हेममालिनीं सूर्यां हिरण्यलक्ष्मीं जातवेदो मावह ताम् आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावोदा स्वस्यां बिन्दे यः शुचिप्रयतो भूत्वा जुहुयात्
सुक्तं पंचदशं च श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां हिरण्यलक्ष्मीं जातवेदो तामावह जातवेदो लक्ष्मीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणाम् अस्य पूर्वार्थमध्यम् अस्ति नाद श्रियं देवीं पवये श्रीर्मां कान् स्वस्मितां हिरण्यप्राकारम् आरतं भवतीं तृप्तां तर्वयन्तीं पद्मेशितां पद्मवर्णां कामयो चन्द्रां प्रभासं यशसा तां पद्मिनीं शरणम् अलक्ष्मीर्मेन शतां तां वृणे आदित्यवर्णे वनस्पतिस्तवृक्षोत बिल्वादस्य फलानि तवसान् मायान्तरायाश्च बाह्या लक्ष्मीपैतु मां देवशककीर्तिश्च प्रादुर्भूतोऽसुराष्ट्रेण कृत्यं कृत्तिपाशामलां ज्येष्ठां लक्ष्मीम् अभूतिम् असमृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां ईश्वरीं सर्वभूतानां तामेव मनसा काममाकुतिं वाच सत्यमसिमयि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशा कर्दमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनीमापसृजन्तु स्निग्धानि चिक्लीतवसमे गृहीणि च देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं चन्द्रां हिरण्यलक्ष्मीं जातवेदो मावह आर्द्रां व्याकरणीं अष्टिं सुवर्णां सूर्यां हिरण्यलक्ष्मीं जातवेदो मावह गावोदास्वस्वान् विन्दे पुरुषानहं यः शुचिप्रयतो भूत्वा जुहुयात् सुक्तं पंचदशं च श्रीकाम शतं जपे श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां हिरण्यलक्ष्मीं जातवेदो तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वम् अस्य पूर्वामृतमध्यम् हस्तिनाथ प्रबोधिनीं श्रियं देवीं पवये श्रीर्मां कान् स्वस्मितां हिरण्यप्राकाराम् आर्द्रं जलधिं तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां तामयो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेन शतां तां वृणे आदित्यवर्णे तव शोधिजातो वनस्पतिस्तवृक्षोत बिल्वादस्य फलानि उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरा कृत्यं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामेव मनसा काममाकुतिं वाच सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशा कर्दमेन प्रजाभूता मयि श्रियं वासय मे कुले मातरं पद्ममालिनीमापसृजन्तु स्निग्धानि चिक्लीत निचदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यलक्ष्मीं जातवेदो आर्द्रां व्याकरणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यलक्ष्मीं जातवेदो तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्वस्वान् विन्देयं यः शुचिप्रयतो भूत्वा जुहुयात् सुक्तं पंचदशं च श्रीकाम शतं जपे श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां हिरण्यलक्ष्मीं जातवेदो तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वम् श्रियं देवीं पवये श्रीर्मां देवीसुतां कां स्वस्मितां हिरण्यप्राकाराम् आर्द्रं जलधिं तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां तामेव चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेन शतां तां वृणे आदित्यवर्णे तव शोधिजातो वनस्पतिस्तवृक्षोत तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतो कृत्यं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामेव मनसा काममाकुतिं वाचा सत्यमसीमयि पशूनां रूपोऽन्यस्य मयि श्रीश्रयतां कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहीणि च देवी मातरं श्रियं वासय
आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्मवालिनीं चन्द्रां मृण्मयलक्ष्मीं जातवेदो आर्द्रां यकर्णीं यष्टिं सुवर्णां हेमालिनीं सूर्यां मृण्मयलक्ष्मीं जातवेदो ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्वस्वां विन्देयं य शुचिप्रयतो भूत्वा जुहुयादात् सुक्तं पञ्चदशचं च श्रीकामशतं जपे श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां मृण्मयलक्ष्मीं जातवेदो ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्य अस्य पूर्वामृतमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीं पवये श्रीर्मां कांसोस्मितां हिरण्यप्राकारां आर्द्रं जलन्तीं तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां तामियो चन्द्रां प्रभासां यशसा जलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेन शतां तां वृणेयादित्यवर्णे तव सोऽधिजातो वनस्पतिस्तव वृक्षो तस्य फलानि तव सानुदन्तो मायान्तरायाश्च बाह्या उपैतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराश्रे निगृत्यं वृद्धिं कृत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीमीश्वरीं सर्वभूतानां तां मनसा कामवाक्पूतिं वाचा सत्यमसीमयि पशूनां रूपोऽन्यस्य मयि श्रीकर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरम् आपसृजन्तु स्निग्धानि चिक्लीतपशमे गृहिणी च देवीं मातरं श्रियं वासय मे आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्मवालिनीं चन्द्रां मृण्मयलक्ष्मीं जातवेदो मार्द्रां यकर्णीं सूर्यां मृण्मयलक्ष्मीं जातवेदो मावताम् आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावोदास्वस्वान् विन्देयं पुरुषानहं या शुचिप्रयतो भूत्वा जुहुयात् सुक्तं पञ्चदशतं च श्रीकामशततं जपे श्रीकामशतम् ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां मृण्मयलक्ष्मीं जातवेदो मावतामावह जातवेदो गामस्वं पुरुषानम् अस्य पूर्वार्थम् कांसोस्मितां हिरण्यप्राकारां आरतं जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियो चन्द्रां प्रभासां यशसा जलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेन शतां तां वृणे आदित्यवर्णे तव सोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वातस्य फलानि उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतो सुरास्ते नृत्यं वृद्धिं तथा क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीमीश्वरीं सर्वभूतानां तां मनसा काममाकुतिं वाच सत्यमसीमयि पशूनां रूपोऽन्यस्य मयि श्रीकर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं आपसृजन्तु स्निग्धानि चिक्लीतपशमे गृहिणी च देवी मातरं श्रियं वासय आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्मवालिनीं चन्द्रां मृण्मयलक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां सूर्यां मृण्मयलक्ष्मीं जातवेदो मावह ताम् आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावोदास्वस्वान् विन्देयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुहुयात् सुक्तं पञ्चदशतं च श्रीकामशततं जपे श्रीकाम ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुद्राय पशुपते कर्णायां मावलिप्ता रौद्रा नभो रूपाः श्री महालक्ष्म्यै नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदक स्नानान्ते वस्त्रेण अङ्गप्रोक्षणम्।
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः सुगन्धितैलानुलेपनं समर्पयामि ततः वस्त्रम् ॐ युवा सुवासा परिभीतागासौ श्रेयान् भवति जा तं धीरासः कवयः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः वस्त्रं समर्पयामि वस्त्रान्ते आचमनीयम् उपवस्त्रं सुजातो ज्योतिषा सह शर्मवरोध रासो अग्ने विश्वरूपं संभयस्य गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः उपवस्त्रं समर्पयामि उपवस्त्रान्ते आचमनीयं जलं समर्पयामि गणेशाय यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं श्रीमन्महागणाधिपतये नमः यज्ञोपवीतं समर्पयामि यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि ततः गन्धं गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामेव श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं विलेपनं सुरश्रेष्ठ चन्दनम् ॐ भ्यां नमः चन्दनान्ते अक्षतान् ॐ अक्षन्नमी मदन्तयव प्रिया दूषतास्तोषतसभानुवो विभ्रान् योजानिन्द्रते हरि अक्षतान् सुरश्रेष्ठ कुङ्कुमाक्ता मया निवेदिता वक्त्याभ्यां नमः अक्षतान्ते सिन्दूरम् ॐ सिन्धोरिव प्राग्भुने सुघनास गणेशाम्बिकाभ्यां नमः सिन्दूरं समर्पयामि सिन्दूरान्ते तिलाक्षतान् ॐ व्रीहयश्चमे यवाश्चमे मासाश्चमे तिलाश्चमे मुदगाश्चमे खल्वाश्चमे यङ्गवश्चमे नवश्चमे श्यामाकाश्चमे नीवाराश्चमे मसूराश्चमे यज्ञेन ॐ अहिरिव भोगैः परेति बाहुञ्जाया हेतिं परिवादमानस्तग्नो विश्वावयुनान् पुमान् पुवांशं परिपात नानापरिमलद्रव्याणि समर्पयामि गणेशाम्बिकाभ्यां नमः महालक्ष्मी नानापरिमलद्रव्याणि समर्पयामि यत्पुरुखं व्यदधु कतिधाव्यकल्पयन्न मुखं किमस्यासित् किं बाहु किमूरुपा माल्यादीनि सुगन्धीनि मालित्यादीनि वे प्रभो मया नितानि पुष्पाणि पूजार्थम् ॐ नमो बिल्मिने च कवचिने च नमो बर्मिणे च वरुथिने च नमः सुताय च सुरसेनाय च दुन्दुभ्याय च काण्डात् प्ररोहन्ति परुखा परुषस्परि ये बानो दूर्वे प्रतनो शास्त्रे ॐ श्रीमन्मागणाधिपाय नमः उमापुत्राय नमः गणाशनाय नमः ईशपुत्राय नमः सर्वसिद्धिप्रदाय एकदन्ताय नमः इव वक्त्राय नमः मूषकवाहनाय कुमारगुरवे नमः रिद्धिश्रीगजाननाय दुर्वाङ्कुरान् समर्पयामि दुर्वाङ्कुरान्ते ॐ महालक्ष्म्यै नमः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पांसुरेश महालक्ष्म्यै नमः तुलसीदलानि समर्पयामि ओम चपलायै नमः पादौ पूजयामि ओम चंचलायै नमः चानुनी पूजयामि ओम कमलायै नमः कटिं पूजयामि ओम कात्यायन्यै नमः नाभिं पूजयामि ओम जगन्मात्रे नमः जठरं पूजयामि ओम विश्ववल्लभायै नमः वक्षस्थलं पूजयामि ओम कमलवासिन्यै नमः भुजौ पूजयामि ओम पद्मकमलायै नमः मुखं पूजयामि ओम कमलपत्राक्षै नमः नेत्रत्रयं पूजयामि ओम श्रियै नमः शिरः पूजयामि ओम महालक्ष्म्यै नमः सर्वाङ्गं पूजयामि ओम अष्टलक्ष्मी ओम आदिलक्ष्म्यै नमः ओम विद्यालक्ष्म्यै नमः
भाग्यलक्ष्मी नमः ओम अमृतलक्ष्मी नमः ओम कामलक्ष्मी नमः ओम शक्तिलक्ष्मी नमः ओम भोगलक्ष्मी नमः ओम योगलक्ष्मी नमः ओम अणिम्नै नमः अणिम्नै नमः महिम्नै नमः ओम गरिम्नै नमः ओम लक्ष्म्यै नमः ओम प्राच्यै नमः ओम प्राकाम्यै नमः ओम ईशितायै नमः ओम वसुतायै नमः पूजयामि ततः धूपम् ॐ धूरसे धुर्वधुर्वन्तं धुर्वतं योऽस्मान् धुर्वतितं धुर्वयं वयं देवानागुं जुष्टतमं देवहूतमं वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्तम आग्रे सर्वदेवानां धूपोऽयं धूपमाघ्रापयामि प्रत्यक्षदीपं चन्द्रमा मनसो जातचक्षुः सूर्यो श्रोत्राद्वायुश्च प्राणस्य मुखादग्निर्जायत प्रत्यक्षदीपं दर्शयामि श्री गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः हस्तौ प्रक्षाल्य नैवेद्यं पुरतः संस्थाप्य तुलसीदलेन बिल्वपत्रेण पुष्पेण आच्छाद्य महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो लक्ष्मी एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती कन्याकुमार्यै च विद्महे कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो देवी प्रचोदयात् आचमनीयम् ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय पंचप्राणेभ्यः स्वाहा ततो धेनुमुद्रां प्रदर्श्य नाभ्या आसीदन्तरिक्षगुं श्रेष्ठोर्जौः पद्भ्यां भूमृदिशास्त्रोत्रा तथा लोकां धेनुमुद्रयामृतिकृत्य ग्रासमुद्रया सन्तर्प्य तालित्रयं पुनराचमनीयं त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनामितो मध्ये मध्ये पानीयम् उत्तरापोषणवक्षप्रक्षालनं मुखप्रक्षालनं पादप्रक्षालनं जलं सौर करोद्वर्तनार्थे चन्दनं अगुंसुनाते अगुंसु पृच्छतां परुखा परुगन्धस्ते सोममोतुमदाय करोद्वर्तनार्थे चन्दनं समर्पयामि ऋतुफलं याः महालक्ष्मी नमः ऋतुफलं हा फलिनिर्या अपला पुष्पायाश्च पुष्पिणी बृहस्पति प्रसूतास्तानो मुञ्चन् इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवेज्जन्म गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः ऋतुफलानि ऋतुफलान्ते ताम्बूलं न अभिखादेवा यज्ञमतन्नतं वसन्तो शासीदाज्यं गृह्मैद्म शरद गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः ताम्बूलपत्रं समर्पयामि हिरण्यगर्भः समवर्तताग्रे भूतसजातः पतिरेकासीत् सदाधार प्रतिविन्द्यामुते मां तस्मै देवाय हिरण्यद्रव्यदक्षिणां गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः हिरण्यद्रव्यदक्षिणान्ते आरार्तिक्यम् या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिवेदी सदा वन्दिता सा मां पातु सरस्वती भगवती निशेष शुक्लां ब्रह्मविचारसार परमा माद्यां जगद्व्यापिनी वीणा पुस्तकधारिणीं वेदान्तारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्दे समूर्जं दुहाना वन्दे वन्दारु मन्दारं वन्दिरानन्दकन्दनम् कन्दनम् अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम्
अङ्गं हरे पुलकभूषणमाश्रयन्ति लिङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला मङ्गल्यदास्तु मङ्गलदेवताया मुक्ता मुहुर्विदधति भजने मुरारे मत्प्राप्रणिहितानि गतागतानि मालादिशोर्मधुकरी महोत्पलेया रामे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानि दक्ष मानन्दहेतुरधिकं मधुविद्दिशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणादरोदरसहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा आनन्दमनिवेशमनन्दतन्त्रम् आकेकरस्थकनीनिकपक्ष्मनेत्रं वृत्ते भवेन्मम भुजङ्गशयाङ्गनाया अवन्तरे मुरजिताश्रुतकौस्तुभेया तारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालं आराधरे स्फुरति या तडिदङ्गने गनेव मातु समस्तजगतां महनीय मूर्ते भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् मल्यभाजि मधुमाथि निमन्मथेन मय्या पदेत्तर्यमन्थरमिक्षणादं मन्दालसं चमकरालय कन्यकाया दद्यादयानुपवनो द्रविणाम्बुधारा अस्मिन् किञ्चन विहङ्गशिशुले नारायणप्रणयिनी नयनाम्बुभावा इष्टाविशिष्टमतयोऽपि ययार्दयार्द इष्टात्पृष्ठपगदं सुलभं जयन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिप्रशिष्टं पुष्करविष्टराया कीर्देवकेति गरुडध्वजसुन्दरीति शाकम्भरीति सस्येखरवल्लभेति सृष्टिस्थितिप्रलयकेन संस्थिताय तस्यै नमोऽस्तु भुवनेक गुरुस्तरुण्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रते नमोऽस्तु रमणीयगुणाणवायै शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकनिभाननाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिताय नमोऽस्तु भूमण्डलनायकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शार्ङ्गायुधवल्लभाय नमोऽस्तु देव्यै भृगुनन्दनाय नमोऽस्तु विष्णोर्रसिस्थिताय नमोऽस्तु लक्ष्मे कमलालयाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुवाक्षि तद्वन्दनानि दुर्वितानि मामेव मातर्निशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्धसम्पदा सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदये स्वरिं भजे सरसिंहये सरोजहस्ते नवरतमांशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् दिग्भस्तिभिः कनककुम्भमुखावशिष्टा सर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममितातिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितपाङ्गै अवलोकय मां किञ्चनानां प्रथमं स्तुवन्ति स्तुतिभिर् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाविनो भवन्ति ते भुवि सुवर्णधारा स्तोत्रं यत्शङ्कराचार्येण त्रिसन्ध्यं यः पठेत् नित्यं सकुबेरसमो भवेत् वन्दे वन्दारुमन्दारम् इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरे पुलकभूषणमाश्रयन्ति लिङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला मङ्गल्यदास्तु मम मङ्गलदेवताय
मुग्धामुर्विदधति वदने मुरारे प्रेमत्र प्रणीतानि गतागतानि मालादिशोर्मधुपरी महोत्पलेया सामे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानि दक्ष आनन्दहेतुरधिकं मधुविद्दिशोऽपि ईशन्निषीदतु मयि क्षणमिक्षणाद इन्दीवरोदर सहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितिकनीपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय वाहन्तरे मुदिजिताशितकौस्तुभेया हारावलीवहरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदारिललितो रसिकैटभारे हरधरे स्फुरतया तडिदङ्गनैव मातु समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथि निमन्मतेन मय्यापतेत्तदीयमन्तरवीक्षणादं मण्डालसंचमकरालय कन्यकाय तद्यदयानुपवनोद्रविणाम्बधारामस्मिन् किञ्चन विहङ्गशिशौ दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयात्र दृष्ट्या त्रिविष्टपदं सुलभं दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्टमं पुष्करविष्टराय निर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयक्लेशि संस्थिताय तस्यै नमस्तु भुवनेकगुरुस्तरुण्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रते नमोऽस्तु रमणीयगुणार्णवायै शक्ते नमोऽस्तु शतपत्रनिकेतनायै पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नारीकनिभाननायै नमोऽस्तु दुग्धोदरजन्मबुद्ध्यै नमोऽस्तु सोमामितसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडितायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णुर्वसिष्ठायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु लक्ष्मी कमलेक्षणायै नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिविरचितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये यत्कटाक्षसम्पासनाविधि सेवकस्य सकलाच सम्पदा सन्तनोति वचनाङ्गमानसे त्वं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धं भगवति हरिवल्लभे मनोगे अनुभूतिकरी प्रसीदमय्यं दिग्धस्तिभिः कनककुम्भमुखावशिष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकादिनाथगृहिणीममिताब्धिपुत्रीं कमले कमलाक्षवल्लभे करुणापूरतरङ्गिते लिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रमकीर्तिं दयाय स्तुवन्ति ये स्तुतिवीरं वीरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिकारुतरभाग्यभागिनो भवन्ति ते भुवि भाविताः सुवर्णधारा स्तोत्रं यशङ्कराचार्यनिर्मितं सन्ध्यं समो भवेत् ॐ वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दरं मन्दानन्दसन्दोहवन्दुरं सिन्धुराननम् अङ्गं हरे पुलकभूषणमाश्रयन्ति मृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायां मुग्धा मुहुर्विदधति वचने मुरारे प्रेमत्रपापणिहितानि गतागतानि मालादिशोर्मधुपरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय
विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमिक्षणार्धं इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्तम् आकेकलस्थितकनीनिकपक्ष्मनेत्रं ते भवेन्मम भुजङ्गशयाङ्गनाय बाहुभन्तरे मुरजिताश्रुतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयाय कालाम्बुदालिलितो रसिकैटभारे धाराधरे स्फुरतियाटलिलङ्गने वा मातु समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्यापदेवमन्थनमीक्षणार्थं मन्दालसं च मकरालय कन्यकाय दद्यादयानुपवनो द्रविणाम्बुधार मस्मिन् किञ्चन विहङ्गशिशो विषण्णे दुष्कर्मकर्ममप्रियचिराय दूरं नारायणप्रणयिनी नयनाम्बुभाव इष्टाविशिष्टमतयोऽपि ययादयाद्य दृष्ट्यात्रिविष्टपदं सुलभं जयन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिविष्टां पुष्टिं कृषिष्ट मम पुस्तरविष्टाय गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेषु संस्थिताया तस्यै नमः श्रीभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिवारणायै नमोऽस्तु दुग्धोदधिनमूर्त्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडितायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिव्यापरायै नमोऽस्तु सारङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूम्यै भुवनप्रसूते नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननियतानि सरोरुवाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये यत्कटाक्षसम्भाषणाभिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वं मुरारिहृदयस्त्वयि भजे सरसिजनिलये सरोजहस्ते धवलतमांशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकैकशीलमह्यं दीर्घस्तिभिः कनककुम्भमुखावशिष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथकेणीममृताभिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं स्तुवन्ति ये गुणाधिका गुरुतर भवन्ति ते भुवि बुधवानि सुवर्णधारा स्तोत्रं यशङ्कराचार्यनिर्मितं त्रिसन्ध्यं यपठे नित्यं स कुबेर वन्दे वन्दारुमन्दारम् इन्दिरानन्दकन्दरम् अमन्दानन्दसन्दोहः बन्धुरं सिन्धुराननम् अंगम हरे पुलकभूषणमाश्रयन्तीं भृङ्गाङ्गनेव मुकुलः अङ्गीकृताखिल विभूतिरपाङ्गलीला मंगलदेवताय मुक्तामुर्विदधति वदने मुरारे प्रेमत्रपापनिहितानि गतागतानि मालादिशो मधुकरैव महोत्फलेया साम्ये श्रियं दिशसागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमिक्षणार्धं मिन्दीवरोदरसहोदरमिन्दिराय
आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेतरस्त्रिगणीनिकपक्ष्मनेत्रम् भूते भवेन्मौजङ्गशयाङ्गनाय भवन्तरे मुरिजिताश्रितकौस्तुभेया धारावलीव हरिनीलमयी भाति कामप्रदा भगवतो विकटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदारि ललितो रसिकैकभारे धाराधरे स्फुरत्या चलितङ्गमेव मातुः समस्तजगमहनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्या पतेतदियमन्तरवीक्षणार्थं मन्दालसं समकरालय कन्यकाय यद्यादयानुगमनो द्रविणाम्बुदाय मस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने कर्म घर्मवसनीयचिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोग्ययादयार्ध इष्टात्रिष्टपदं सुलभं जयन्ते दृष्टिप्रविष्टकमलोद्धरदीप्तिनिष्ठां पुष्टिं कृषिश्च मम पुष्करविष्टाय गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्वरूपिणे श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणाणवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमावृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडितायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु कीर्त्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननियतानि सर्वोर्वाक्षि कविवन्दनानि दुरिताहरणोद्यतानि मामेवमातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाभिः सेवकस्य सकलार्थसम्पदा सन्तनोति वचनाङ्गमानसयस्मां पुरारिहृदयेश्वरीं भजे सरसिनिलये सरोजहस्ते कमलकमार्जुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिगहस्तिवीकनकुम्भमुखावशिष्ट वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृता कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गिते अवलोकय मामकिञ्चनानां प्रथमं पात्रमचुसुन्दराय स्तुवन्ति ये स्तुतिवीरमुनिर्मान् त्रयीमयी त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुरिभुरिभाविताशया सुवर्णधारासूत्रं यत्शङ्कराचार्यनिर्मितं त्रिसन्ध्यविलम्बे नित्यं सर्वेषु भवेत्। ओम अग्निर्ज्योतिज्योतिरग्निः स्वाहा सूर्यो ज्योतिज्योतिः सूर्यः स्वाहा अग्निर्वचो ज्योतिर्वचः स्वाहा ज्योतिर्वचः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। आरती ओम इदगुं हविः प्रजननं मे अस्तु दशवीरगुं सर्वगणगुं स्वस्तये आत्मसनि प्रजासनि अग्निः प्रजां बहुलां मे करोतन्नं पयोरेतो अस्मासु दत्ता अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिज्योतिः यः स्वाहा अग्निवचो ज्योतिर्वचः
सूर्यो वर्चो ज्योतिर्वचः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योति ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं असितगिरिशमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लीखनीपत्रं लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशकारं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविडं त्वमेव सर्वं ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्देवाः ब्रह्म शान्ति सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिः यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरुदयाभ्यो भयं नः पशुभ्यः शान्तिर् मंत्रपुष्पांजलिं हरि ओम यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न महिमानः सचन्त यत्र पूर्वे साध्व्याः ओम राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे श्रमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो कुबेराय वै श्रवणाय महाराजाय नमः ओम विश्वदशक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत संबाहुभ्यां दमति सम्पदत्रैर्द्या वा भूमि जनेन्द्रि नाना सुगंधपुष्पाणि यथा कालोद्भवानि च पुष्पांजलिर्मया दत्तं गृह्णान परमे महालक्ष्म्यै नमः मंत्रपुष्पांजलिं समर्पयामि। इंद्र वाला मंत्र बोलो। ओम इंद्र आसान्येता बृहस्पति दक्षिणा जिज्ञाः पुरयेतु सोमा सेनानाम् अभिवञ्जतीनां जयन्तीनां ऋतु अग्नि वाला अग्ने तव देव पायुर्भिर्मघो नो रक्षतन् वशवन्द्य त्रातातो कस्य तनये गवामस्य निमेखगुं रक्षमाण सर्वभृते उत्तर कुबेर स्वाहा स्वाहा घर्माय स्वाहा घर्माय ओम असुन्वन्तमयमानच्छमिष्यति नश्येतामन्विः तस्करस्य अन्यमस्मदिच्च सात इत्या नमो देवी तुभ्यमस्तु ओम तत्त्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो अहेडमानो वरुणेह बुद्धिर्षगुं समाम् ओम आनो नियुद्भिः सतिभिरध्वरगुं सहस्ते विरूपयाय जम्मा वायो अस्मिन् सवने मादयस्य दुर्यं पात स्वस्तिभिः सदा नः ओम वयगुं सौमव्रते तव मनस्तनु सुप्रता प्रजावन्तश्च चेमहि एकते रुद्रभ ईशानं जगतस्तस्तु सरस्वतीं धियञ्जिन्नमवसे भूमहे वयं मानो यत् अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यो सर्वेभ्यो सर्वेभ्यो नमस्ते तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु नाना सुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृह्णान महालक्ष्म्यै नमः श्रीमन्मागणाधिपतये नमः श्रीदेव्यै नमः मंत्रपुष्पाञ्जलिं समर्पयामि विशेषार्घ्यम् रक्ष रक्ष महा भक्तानां वयं त्वयि मातुरकृपासिन्धो शर्मा वरदसंवरं देहि वाञ्छितम् अनेन सफलार्घ्येण फलदोस्तु सदा महालक्ष्म्यै नमः श्रीमन्मागणाधिपतये नमः श्रीदेव्यै समर्पयामि अनया पूजया महालक्ष्मी तां नमः सदा शिवार्पणमस्तु। शांतानंद जी कहाँ हैं?